शीतलाष्टकम्। अस्य श्रीशीतलास्तोत्रस्य महादेवऋषिः अनुष्ठुपछन्दः शीतला देवता। लक्ष्मीर्बीजं भवानी शक्तिः सर्वविस्फोटक निवृत्त्यर्थे जपे विनियोगः। ईश्वर उवाच वन्देऽहं शीतलां देवीं रासभस्थां दिगम्बरां। मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकां। वन्देऽहं शीतलां देवीं सर्वरोगभयापहां। ग्रामासाद्य निवर्तेत विस्फोटकभयं महत। शीतले शीतले चेतीयो बृहद्हा पीडितः। विस्फोटकभयं घोरम् क्षिप्रं तस्य प्रणश्यति। यस्त्वामुदकमध्ये तु ध्यात्वा सम्पूजयेन्नरः। विस्फोटकभयं घोरम् गृहे तस्य न जायते। शीतले ज्वरदग्धस्य पुतिगन्धयुतस्य च प्रणष्टचक्षुः पुंसत्वा माहुर्जीवनौषधम्। शीतले तनुजानरोगान् नृणां हरसि दुस्त्यजान्। विस्फोटकविदीर्णानां त्वमेकामृतवर्षिणी। गलगण्डग्रहारोगाय चान्यै दारुणा नृणां। त्वदनुध्यानमात्रेण शीतले यान्ति सक्षयम्। न मन्त्रो नौषधं तस्य पापरोगस्य विद्यते। त्वामेकां शीतले धात्रीं नान्यां पश्चामि देवताम्। मृणालतन्तुसदृशीं नाभिर्हुन्मध्यसंस्थिताम्। यस्त्वां सञ्चितयेद्देवी तस्य मृत्युर्न जायते। अष्टकं शीतला देव्या यो नरः प्रपठेत् सदा। विस्फोटकभयं घोरं
गृहे तस्य न जायते श्रोतव्यं पठितव्यं च श्रद्धाभक्ति समन्वितैः उपसर्गविनाशाय परं स्वत्ययनं महत शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः। रासभोगर्दभश्चैव खरो वैशाखनन्दनः शीतलावाहनश्चैव दूर्वाकन्दनीकृतन्नः एतानि खरनामानि शीतलाग्रे तु यः पठेत तस्य गेहे शिशूनां च शीतलारुङ्गन जायते शीतलाष्टकमेवदं न देयं यस्य कस्यचित् दातव्यं च सदा तस्मै श्रद्धाभक्तियुताय वै। इति श्रीस्कन्दपुराणे शीतलाष्टकं सम्पूर्णम्।